प्रवते दे वासुदेवाय देवाय, ओम् स्रेक्रिष्ण परमात्मने नमा, ओम् दशवं इडवत्यारग, इन्द्रद्युम्न इंद्रद्युन्य, भक्तात्मा चन्दद्रौ कदाचित् त्वत्सेवाया मह्नदीरानुलोके नैवागस्त्यम् प्राप्तमातिथ्यकामम् कुम्भोद्भूति क्रोधभार ब्दात्मातुं हस्ति भूयं भजेति षब्धैर्यं प्रत्यगात्सोऽपि लेभे हस्तीद्रत्वं त्वत्स्मृतिव्यक्तिधन्यम् दुग्धाम्भोदेर्मध्यभाचित्रिकूडे क्री सर्वा जून्त्यवर्तिष्ठशक्त्या तोद्भक्तानाम् पुत्र नोत्कर्षलाभ स्वेन स्थेम्ना दिव्यदेशत्वशक्त्या खेदान प्रजानन् कदाचि शैलप्रादे घर्मतान्दसरस्या यूथै सार्थम् त्वत्प्रणुन्नोभिरेमे हुःस्तावद्देवलस्य ्राही भूतस्तज्जले वर्तमान जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकाना तुत्सेवाया वैभवा दुर्निरो द्यन्तं तं वल्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्धे नक्राक्रान्तम् हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्ति शुण्ढोक्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तम् स्तोत्रश्रेष्ठं स्तोत्रश्रेष्ठम् परात्मन् श्रुत्वा स्तोत्रम् निर्गुणस्थम् समस्तं ब्रह्मेशादीर्नाहमित्यप्रयाते सर्वात्मा त्वम् भूरिकारुण्यवेदाद। प्रेक्षितो भू हरे गुरुवाैरप्पाशरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविंद गोविन्द गो श्रुत्वा स्तोत्रम् निर्गुणस्थं समस्तम् ब्रह्मेशाद्यैर्नाहमित्यप्रयाति सर्वात्मा त्वं भूरिकाण्यवेगा भूपुरस्ताद हस्ती हस्तपत्मेन धृत्वा चक्रेणत्वं नक्रवर्यं व्यतारि गन्धर्वेस्मिन् मुक्तशापे स हस्ते त्वत्सारूप्यम् प्राप्य देदीप्यते स्म एतद्वृत्तम् त्वां च मां च प्रदेयो गायेत्सोऽयं भूयसे श्रेयसे स्याद् इत्युक्तैनम् तेन सार्धम् गतस्त्वम् धिष्ण्यम् विष्णो पाहि वातालयेश एतद्वृत्तं त्वां च मां च भूयसे श्रेयसे स्याद इत्युक्त्वैनं तेन सार्धम् गतस्त्वम् विष्णो पाहि वातार हरे हरे शरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दगोविन्द